ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्दिव्यतीयप्रकरणं पठन्तः स्मः। प्राग्दिव्यतीये प्रकरणे अस्मिन् अस्य प्रकरणस्य तत्र द्वितीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अस्मिन् द्वितीये पाठे सर्वादौ अस्माभिः सूत्रं पठितम् अनुदात्तादेश्च इति। तत्र तादृशं प्रातिपदिकं यत् प्रातिपदिकम् अनुदात्तादि भवति तादृशात् प्रातिपदिकात् तत्र ऐ इति प्रत्ययः भवति इति तस्य सूत्रार्थः दृष्टः। तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे अपि च षष्ठ्यन्तात् अयं प्रत्ययः भवति। तत्र दाधित्थं कापित्थम् इत्यादीनि रूपाणि साधितानि। ततः पलाशादिभ्यो वा इति सूत्रम् अग्रिमम् अस्माभिः पठितं। तत्र पलाशादिगणपठितेभ्यः शब्देभ्यः तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे यथाविहितं प्रत्ययाः भवन्ति इति। तत्र पालाशं खादिरं कारीरम् इत्यादीनि उदाहरणानि अस्य सूत्रस्य दृष्टानि। ततः परं शम्या श्लिङ् इति सूत्रं पठितं। तत्र शमि इत्यस्मात् तस्य अवयवः तस्य विकारः इत्यनयोः अर्थयोः श्लङ् इति प्रत्ययो भवति। तस्य अर्थः दृष्टः। तत्र शामिलं भस्म शामिली सृकु इति उदाहरणद्वयम् अस्माभिः साधितं। ततः परं मयिडवैतयोर्भाषायां भक्ष्याच्छादनयोः इति सूत्रं तत्र अस्माभिः पठितं। तत्र मयट् इति प्रत्ययः भवति तत्र भाषायां गम्यमानायाम् अभक्ष्यार्थे अनाच्छादनार्थे च। तत्र प्रकृतिमात्रात् मयट् वा भवति विकारावयवयोः अर्थयोः इति अर्थः दृष्टः सूत्रस्य। अश्ममयम् आश्मनम् इति तत्र उदाहरणं साधितं। मौद्गः सूपः कार्पासम् आच्छादनमिति प्रत्युदाहरणद्वयं च तत्र दृष्टं। ततः परं तत्र नित्यं वृद्धशरादिभ्यः इति सूत्रं पठितं। नाम वृद्धसंज्ञकः यः शब्दः शरादिगणे च पठितः यः शब्दः तस्मात् शब्दात् नित्यं नाम नित्यतया तत्र मयट् इति प्रत्ययः भवति। आम्रमयं शरमयम् इति रूपद्वयं तत्र साधितं। तत्रैव एकाचो नित्यमिति वार्तिकमपि पठितं। त्वङ्मयं वाङ्मयम् इति उदाहरणद्वयं तत्र अस्माभिः साधितं। ततश्च तत्र युक्त्या आप्यम् इत्यपि रूपं साधितम्। अम्मयम् इति मयट् मयटि सति तु सिद्ध्यत्येव। तत्र आप्यम् इत्यत्र तस्येदम् इत्यनेन अण् आदौ विधीयते। ततः स्वार्थे ष्ञिङ् अत्र विधीयते। स च ष्ञिङ् चातुर्वर्ण्यादीनां स्वार्थे उपसंख्यानम् इत्यनेन विधीयते। ततश्च तत्र अग्रे सूत्रं पठितं गोश्च पुरीषे इति। गोश्च पुरीषे इति नाम गोशब्दात् पुरीषार्थे गोः पुरीषार्थे मयट् प्रत्ययः भवति। गोः पुरीषं गोमयम् इति। अयञ्च विकारार्थे अथवा अवयवार्थे न भवति।
नाम गोः विकारे अथवा गोः अवयवार्थे अयमर्थः न भवति। परन्तु अयम् अर्थः तत्र तस्येदम् इत्येव वर्तते इति तत्र युक्त्या सिद्धान्तः अस्माभिः ज्ञातः दृष्टः। समीचीनम् इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं तद्धितेषु प्राग्दीव्यतीयप्रकरणस्य द्वितीयः पाठः आसीत्। अधुना तावत् तद्धितेषु प्राग्दीव्यतीयप्रकरणस्य अस्य तृतीयः एषः पाठः आरब्धः भवति। तत्र सर्वादौ सूत्रम् अस्माभिः पठ्यते। पिष्टाच्च अपि च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत्। यद्यपि पुरीषं नगोर्विकारो नाप्यवयवः तथापि तस्येदम् इत्यर्थे अयं प्रत्ययः इति विषयः गतपाठे अस्माभिः पठितः। तत्र अग्रिमं सूत्रम् अस्माभिः अधुना आरब्धमेव वर्तते। पिष्टाच्च इति तत्र सूत्रे द्वे पदे स्तः। पिष्टात् इति एकं पदं वर्तते, च इति पदान्तरं वर्तते। तत्र पिष्ट इति शब्दस्य पञ्चम्यन्तं भवति। पिष्टात् इति वयं जानीमः। च इति अव्ययपदं भवति। प्रकृते तस्य विकारः इति सूत्रं मयिड् वैतयोर्भाषायामभक्ष्याच्छादनयोः इत्यस्मात् मयिट् तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्यादीनि सूत्राणि अनुवर्तन्ते। ततः सूत्रार्थः अत्र अस्माभिः भवति कर्तव्यः। तत्र व्याख्यातारं पश्यन्तु कथयति। शेषपूर्णेन सूत्रं व्याचष्टे, नाम शेषपूर्णेन सूत्रस्य व्याख्यानं करोति इति। मूले पश्यन्तु किं कथयति। मयिट् स्याद् विकारे, एवं खलु। नाम पिष्ट इति शब्दात् मयिट् इति प्रत्ययः विकारार्थे भवति इत्यर्थः। एवं खलु। उदाह्रियते पिष्टमयं भस्म, एवं खलु। पिष्टस्य विकाररूपम् इदं भस्म इति। आदौ पिष्टम् आसीत्, तस्य पिष्टस्य ज्वालनं कृतं, ततः विकारत्वेन भस्म लब्धं। तद्भस्म कस्य विकारः? पिष्टस्य एव विकारः खलु। तर्हि पिष्ट इति षष्ठ्यन्तात् तत्र मयट् इति प्रत्ययः भवति। मय इति अवशिष्यते। पिष्टमय, पिष्टमयसु अं पूर्वरूपादिकं विधाय पिष्टमयम् इति सिद्ध्यति। ततः प्रयोगस्तु सिद्धः। अत्र एकमेव उदाहरणं सम्भवति। विशिष्टः कश्चन विचारः व्याख्यायां कृतः वर्तते। क्षन्तव्यः, मूले कृतः वर्तते। व्याख्यायां तु तस्य चर्चा एव न कृता वर्तते। अस्तु, किमुक्तं पश्यन्तु। कथं पैष्टी सुरेति। पैष्टी सुरा इत्यस्ति किञ्चन उदाहरणं। नाम प्रकृते आक्षेपः कः? अर्थात् पिष्टस्य विकारभूता एषा सुरा। सुरा नाम मदिरा इत्यस्यापि नाम वर्तते, औषधविशेषस्यापि नाम वर्तते। तर्हि तत्र पिष्टस्य विकारः इत्यस्मिन् अर्थे पिष्टाच्च इत्यनेन सूत्रेण मयट् प्रत्ययः स्यात् खलु। पिष्टमयी सुरा इति वक्तव्यं स्यात् खलु।
तर्हि पैष्टीसुरा इति नाम कश्चन प्रयोगः दृश्यते, काव्ये वा अथवा वाङ्मये वा क्वचित् अयं प्रयोगः दृश्यते। तर्हि कथं वा पैष्टीसुरा इत्युच्यते? तर्हि तत्र उच्यते सामान्यविवक्षायां तस्येदं मिथ्यण इति। नाम प्रकृतिविकारार्थम् अविवक्ष्य सामान्यैव काचिद् विवक्षा क्रियते। नाम पिष्टस्य इदं तत् किमपि भवितुमर्हति। पिष्टसकाशात् लब्धा या सुरा तस्य विकाररूपेण, पिष्टे सुरायाञ्च सम्बन्धविशेषं संस्थाप्य तस्य इदं, पिष्टस्य इयं सुरा इति अर्थे तत्र तस्येदम् इत्यनेन अण पैष्टि इति रूपमपि साध्यते। पिष्टशब्दात् अण आदिवृद्धिः, पैष्ट, ततः परं तत्र अणिसति टकारोत्तरवर्तिनः अकारस्य लोपः, तदेव पैष्ट इत्यत्र अण्णन्तत्वात् अणन्तत्वात् टिड्ढणे इत्यनेन ङीपि पैष्टि इति रूपं सिद्धं भवति। एवं खलु इति मूले कश्चन विचारः उक्तः। अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते संज्ञायां कन् इति। तत्र संज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। संज्ञा इति शब्दस्य कन् इति प्रथमान्तं भवति। तत्र पिष्टाच्च इत्यस्मात् सूत्रात् पिष्टात् इत्यनुवर्तते, तस्य विकारः इति आयाति। तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते अपि अत्र अनुवर्तन्ते। अर्थः सूत्रस्य कः इति चेत् संज्ञायां गम्यमानायां तस्य विकारः इत्यस्मिन् अर्थे षष्ठ्यन्तात् पिष्ट इति शब्दात् कन् इति प्रत्ययः भवति। व्याख्याता कथयति विकारविशेष इति। मूले पश्यन्तु, मूले किं कथयति? ग्रन्थकारः पिष्टात् इत्येव, पिष्टस्य विकारविशेषः पिष्टकः इति। तत्र पिष्टशब्दादेव प्रत्ययः भवति, नाम पिष्टस्य विकारविशेषः भवति कः? पिष्टकः। एषा काचित् संज्ञा वर्तते। कथयति पूपो पूपः पिष्टकः स्यात्। कथयति अपूपः इत्यर्थः। अपूपस्य नामान्तरं भवति पिष्टकम्। अग्रे कथयति तदाह पूपो पूपः पिष्टकः स्यादित्यर्थः, स्यादिति। अमरकोशस्य इदम् उदाहरणं। कथयति अमरकोशोऽयम्। अमरकोशस्य इदं वाक्यं मूले प्रदत्तं वर्तते। एवमेव केचन अद्यत्वे आधुनिकाः पिष्टस्य निर्मितं भवति खलु, आङ्ग्लभाषायाम् उच्यते बिस्किट्, तस्य कृते सुपिष्टकम् इति वदन्ति। तत्र तैः सु इति योजितः, परन्तु अपूपस्य संज्ञाविशेषः पूर्वम् एषा काचित् पिष्टकः इति भवति स्म। अधुनापि व्यवहर्तुं शक्यते अस्माभिः। अग्रे कथयति व्याख्याता पुरोडाशस्तु न पिष्टकः, तस्य अनपूपत्वात्। पुरोडाशः यज्ञे प्रयुज्यमानः कश्चन पदार्थविशेषः। पञ्चसूकपादेषु संस्क्रियमाणः अथवा संस्क्रियते कश्चन पदार्थविशेषः पुरोडाशः इत्युच्यते। सः तु पिष्टकः न भवितुमर्हति।
पिष्टेन तस्य निर्माणं स्यान्नाम अथवा तस्यैव विकारभूतं तत् स्यान्नाम, परन्तु सः न अपूपः। अतः तस्य कृते पिष्टकः इति वक्तुं न शक्नुमः इति कथयति। अग्रे कथयति, अतुङ्गम अनपूपाकृतिम् अश्वशफमात्रं पुरोडाशं करोति इति श्रुतेः इति। अतुङ्गम् अनपूपाकृतिं, अपूपाकृतिः न भवति तस्य, कस्य, पुरोडाश इत्यस्य। अश्वशफमात्रम्, अश्वस्य यावान् शफः भवति तावान् तस्य परिमाणः भवति, पुरोडाशं करोति इति श्रुतेः। इति यागादिषु क्वचित् तथा, अथवा यागादिप्रसङ्गे तथा क्वचित् पुरोडाशस्य आकारविषये क्वचित् चर्चा कृता स्यात्। तत्रत्यां पङ्क्तिम् आनीय व्याख्याता अत्र उपस्थापितवान् अस्ति। अतः पुरोडाशः भिन्नः, अपूपः भिन्नः, अर्थात् अपूपाख्यः पिष्टकः भिन्नः, पुरोडाशः भिन्नः। पुरोडाशस्य कृते अपूप इति वयं वक्तुं न शक्नुमः इति एषः प्रतिपादितवान्। यद्यपि मूले नायं विषयः, तथापि ग्रन्थकारेण अस्मत् स्पष्टतायै इदमुक्तम्। सम्यक्, एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं तत्र वर्तते व्रीहेः पुरोडाशे इति। तत्र व्रीहेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। पुरोडाशे इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र उच्यते, अदु किं किम् अनुवर्तते तत् पश्यामः। तस्य विकारः मयिड् वैतयोः इत्यादि सूत्रात् मयिट्, तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा, एतत् अत्र अनुवृत्त्या अधिकारेण वा लभ्यते। ततः सूत्रार्थः मूले तु उक्तं तावत् किं, मयट् स्यात् तावदेव। व्याख्याता स्पष्टीकरोति, पुरोडाशात्मके विकारे नित्यं मयट् स्यादित्यर्थः। नाम व्रीहेः विकारः यदि पुरोडाश एव स्यात् तदा नित्यतया मयट् प्रत्ययो भवति इति कथयति। तत्र अग्रे कथयति व्याख्याता, तर्हि बिल्वादिगणे पाठः किमर्थं? व्रीहिशब्दस्य बिल्वादिगणे पाठः कुतः इत्यतः किं व्रैहम् अन्यत्, बिल्वादिभ्योऽण् इति खलु पूर्वं पठितं, तत्र व्रीहिशब्दोऽपि वर्तते। व्रैहम् अन्यत् तत्पश्चात् कथयिष्यति, परन्तु उदाहरणं तु किं, व्रीहिमयः पुरोडाशः सूत्रस्य, नाम मूले बिल्वादिगणे पाठः कुतः इति मूले पश्चात् कथयिष्यति। आदौ मूले उदाहरणं तु पूर्वं कथितं वर्तते। ततः अपि पूर्वं किमुक्तं, बिल्वाद्यणोपवादः, बिल्वादिभ्योऽण् इत्यनेन सूत्रेण यः अण् विधीयते तस्य अणः अयम् अपवादो भवति। कः? व्रीहेः पुरोडाशे इत्यनेन विहितः मयट्। सम्यक्, अतः व्रीहिमयः पुरोडाशः इति तत्र उदाहरणं भवति। अग्रे उच्यते व्रैहम् अन्यत्, तदेव नाम बिल्वादिगणे पाठः कुतः? नाम व्रैहम् अन्यत्, नाम व्रीहेः पुरोडाशभिन्नः यः विकारः वर्तते सः तु व्रैहम् इत्येव,
पुल्लिङ्गे चेत् व्रैहः, नपुंसकलिङ्गे चेत् व्रैहम् इत्येव, तत्र तु अणेव भवति। परन्तु विकारः यदि पुरोडाशः तर्हि तु मयडेव। सम्यक् इति अस्मिन् सूत्रे अस्ति कश्चन विशेषः। ततः अग्रे सूत्रं वर्तते अग्रिमम्। असंज्ञायां तिलयवाभ्याम् इति। असंज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तं रूपम्। तिलयवाभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं रूपम्। एवं खलु? तत्रोच्यते नित्यं मयडिति शेषः। व्याख्यात्र उच्यमानं वर्तते, परन्तु अत्र आदौ पदपरिचयः। असंज्ञायाम् इति सप्तम्यन्तमुक्तं। कः तत्र विग्रहः इति चेत् न संज्ञा असंज्ञा, तस्याम् असंज्ञायां नहि तत्पुरुषसमासः। तिलश्च यवश्च तिलयवौ तयोः तिलयवयोः ताभ्यां तिलयवाभ्याम् इतरे, अत्र इतरेतरयोगद्वन्द्वसमासः। तस्य विकारः इत्यनुवर्तते। मयिड् वैद्ययोर्भाषायां विवक्षाच्छादनयोः इत्यस्मात् मयिट् इत्यनुवर्तते। तथिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतत् अपि सर्वम् अत्र अनुवर्तते। सम्यक्। ततश्च तत्र सूत्रार्थः कर्तव्यः। व्याख्याता कथयति नित्यं मयडिति शेषः। नाम संज्ञाविषयः यदा न विवक्षितः भवति असंज्ञायां गम्यमानायां, तदा तिल अपि च यव इत्याभ्यां प्रातिपदिकाभ्यां विकारार्थे, नाम तस्य विकारः इत्यस्मिन् अर्थे तत्र मयट् इति प्रत्ययो भवति इत्यर्थः। तिलमयं यवमयम् इति रूपद्वयं साधितं। तर्हि कथं विग्रहः? तिलानां विकारः तिलमयम्, एवं यवानां विकारः यवमयं मयटि सति रूपद्वयं सिद्ध्यति। अग्रे उच्यते यावक इति। नाम मूले पश्यन्तु। संज्ञायां तु तैलं यावकः। नाम संज्ञायां गम्यमानायां तु तिलस्य विकारः तैलं, तत्र अणेव भविष्यति, औत्सर्गिकः। यावकः कथयति यवशब्दात् विकारे अण, एवं खलु? यावः इति याव इति शब्दः सिद्धः भवति। ततः कथयति ततः यावादिभ्यः कन् इति स्वार्थे कन्। यावादिभ्यः कन् इत्यनेन स्वार्थिकः कन्, स्वार्थिकः कन् अग्रे पठिष्यते। स्वार्थिकः कन् भवति, अतः यावकः इति रूपं तत्र सिद्धं भवति। सम्यक्। अत एव तत्र मूले उक्तं संज्ञायां तु तैलं यावकः इत्येव रूपम् इति। अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अत्र अस्ति तालादिभ्योऽण् इति। तत्र प्रथमं पदं वर्तते तालादिभ्यः, द्वितीयं वर्तते अण्। एवं खलु? तालः, ताल आदौ येषां ते तालादयः, अण् इति प्रथमान्तम्। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे अनुवर्तते वा न वा इति द्रक्ष्यामः एकवारं व्याख्यायां। तस्य विकारः इति तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतच्च सर्वम् अनुवर्तते। तत्र सूत्रार्थः तालादिगणपठितेभ्यः शब्देभ्यः तस्य अवयवः तस्य विकारः इत्यस्मिन् अर्थे अणप्रत्ययः भवति। सद्यः एतं सूत्रार्थं
स्वीकुर्मः। गणे के शब्दाः नाम तालादिगणे के शब्दाः सन्ति इति अधुना वयं पश्यामः। बार्हिण, इन्द्रालिश, इन्द्रादृश, इन्द्रायुध, चय, श्यामाक, पीयूष एते शब्दाः तालादिगणे पठिताः वर्तन्ते। सम्यक्। तत्र एकं गणसूत्रमपि वर्तते, आरम्भे एव पठ्यते, तालाद्धनुषि इति। तत्र कथयति व्याख्याता, तालाद्धनुषि इति गणसूत्रमिदं नाम तालादिगणे पठितमिदं सूत्रं वर्तते। सम्यक्। तालशब्दात् विकारार्थकः अणप्रत्ययः धनुरर्थे भवति इत्यर्थः। तत्र मूले कथयति, गणसूत्रादपि पूर्वं कथयति, ऐं मयटोरपवादः। ऐं प्राप्तः भवति, मयट् च प्राप्तः भवति, तयोः उभयोः अपि अयम् अपवादः अण भवति तालादिभ्यो ण इत्यनेन विधीयमानः। तत्र कथयति तालं धनुरिति। तालम् इति धनुषः अपि एकं नाम भवति, एवं किल? अग्रे उच्यते अन्यत् तालमयम् इति। नित्यं वृद्धशरादिभ्यः इति मयटोपवादः। तालशब्दः वृद्धसंज्ञकः खलु, कथं मयट् प्राप्तः भवति परन्तु अणेव भवति इति। तर्हि तत्र ताल इति शब्दात् मयट् न भवति परन्तु अण एव भवति। तर्हि ताल अण षष्ठ्यन्तात् अण भवति। ततः तालम् इत्येव सिद्ध्यति वा न वा? अणि सति तालशब्दात् अणं कुर्मः यदि पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धौ ताल इत्येव खलु सिद्ध्यति, तालम् इत्येव रूपं सिद्ध्यति। तर्हि तदेव तालस्य विकारः अथवा तालस्य अवयवः तालं, तालस्य अवयवः तालः अथवा अवयवः नपुंसकः, नपुंसकलिङ्गे विद्यमानः यदि कश्चन तर्हि तालम् इति वा प्रयोक्तुं शक्नुमः खलु। ततः तदेव उक्तमेव नित्यं वृद्धशरादिभ्यो इति मयट् प्राप्ताः, अतः तं मयटं प्रबाध्य अणेव भवति इति मूले उक्तं। किं पश्यन्तु, अन्यत् तालमयं नाम तालमयम् इति तु अन्यत्, तस्य भिन्नः अर्थः भवति, एवं खलु? तालस्य विकारः तत्र तालस्य नैव तालं धनुः न भवति। मया पूर्वम् असङ्गतम् उक्तं, तत्र किञ्चित् परिष्कारः कर्तव्यः। तालं धनुः न भवति, तालं तु कश्चन वृक्षविशेषः, तालः वृक्षविशेषस्य नाम भवति, परन्तु तेन वृक्षविशेषेण यदि तस्य विकारभूतः धनुः निर्मीयमाणः भवति, तद्धनुः तालं भवति। तस्मिन् अर्थे एव अत्र तालशब्दात् अण भवति इत्यर्थः तालाद्धनुषि इति गणसूत्रस्य। अतः उदाहरणं किं भवति? तालं धनुः, तालस्य विकारः तालवृक्षः यः वर्तते तस्य काष्ठादिभिः निर्मितम् इदं धनुः तालं धनुः भवति इत्यर्थः। यदि विकारभूतं धनुः नास्ति, अन्यत् किमपि वर्तते, तर्हि तु मयडेव भविष्यति। मयटि सति तालमयम् इति रूपं तत्र सेत्स्यति, एवं खलु? तर्हि सः अन्यविधविकारः भवितुमर्हति, धनुः विहाय इति अवगन्तव्यम्।
अस्तु, तत्र इन्द्रायुध इत्यपि अस्ति, तत्र उदाह्रियते ऐन्द्रायुधं। तत्र कथयति अनुदात्तादेश्च इति अयोपवादः समासस्वरेण अन्तोदात्तत्वात् इति। अनुदात्तादेश्च इत्यनेन ऐं प्राप्तः तस्य अयम् अपवादो भवति। नाम समासस्वरेण तत्र अन्तोदात्तत्वं भवति समासस्य इति अग्रे पठिष्यते। अन्तोदात्तत्वात् अनुदात्तादिः अयं शब्दः सम्पद्यते। कः? इन्द्रायुध। अनुदात्तादिः यदि सम्पद्यते तर्हि अनुदात्तादेश्च इत्यनेन तत्र ऐं प्राप्तः भवति। तमयं प्रबाध्य प्रकृते अणविधीयते तालादिभ्योऽण इत्यनेन, अतः ऐन्द्रायुधम् इति रूपं भवति। सम्यक्। इन्द्रायुधस्य विकारः इत्यस्मिन् अर्थे। वस्तुतः अवयवचर्चा तु एतेन न कृता, अतः विकारार्थः एव अत्र अनुवर्तते इति व्याख्यां दृष्ट्वा अवगम्यमानं वर्तते। भवतु इति एषः कश्चन विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रमधुना पश्यामः। अग्रिमं सूत्रमस्ति जातरूपेभ्यः परिमाणे इति। तत्र जातरूपेभ्यः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। परिमाणे इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। प्रकृतसूत्रं प्रति तदेव तालादिभ्योऽण इत्यस्मात् सूत्रात् अण इत्यनुवर्तते। तस्य विकारः अपि च तद्धिताः प्रत्ययः परश्च इति सर्वमपि अनुवर्तते। समीचीनं। ततः सूत्रार्थः कर्तव्यः। मूले तु कथयति किम्? अणिति। मूले पश्यन्तु, अण तावदेव कथयति। अग्रे कथयति शेषपूरणं। नाम शेषपूरणेन इदं सूत्रमत्र व्याख्यातं वर्तते। तत्र नाम जातरूपेभ्यः इति पञ्चमी उक्ता वर्तते खलु। जातरूप इति कस्य अर्थः भवति? जातरूप इति कस्य नाम भवति चेत् सुवर्णस्य नाम भवति। जातरूप इत्यस्य अर्थः सुवर्णः इति भवति। गोल्ड् इति आङ्ग्ले उच्यते खलु। तदेव व्याख्याता कथयन् अस्ति जातरूपं सुवर्णं। सूत्रार्थं बोधयन् अस्ति। जातरूपं किं भवति? सुवर्णम्। अग्रे उच्यते तद्वाचिभ्यः अण स्यात्। जातरूपवाचकाः ये शब्दाः वर्तन्ते तेभ्यः अण इति प्रत्ययः भवति। परिमाणे विकारे गम्ये इत्यर्थः। यदि विकारः परिमाणत्वेन विवक्षितः वर्तते तदा इत्यर्थः। एवं खलु। उदाहरणे इतोपि अर्थस्य स्पष्टता भविष्यति। तत्र उच्यते ननु जातरूपशब्दस्य एव कुतो न ग्रहणम् इत्यत आह। नाम जातरूपशब्दः एव कुतः न गृह्यते अणं कर्तुम्। अतः तत्र स्पष्टतां करोति किं? बहुवचनात् पर्यायग्रहणम्। नाम जातरूपशब्दः एव यदि विवक्षितः स्यात् तर्हि जातरूपात् परिमाणे इत्येव खलु वदति स्म।
वा न वा? परन्तु तथा तु नोक्तवान्। जातरूपेभ्यः इति बहुवचनम् उक्तवान्, वा न वा? बहुवचनम् उक्तवान् इति कृत्वा तत्र जातरूपवाचकाः अथवा जातरूपस्य पर्यायशब्दाः ये अन्ये वर्तन्ते जातरूपार्थे, ते सर्वेपि अत्र ग्राह्याः इत्यर्थः। अग्रे उच्यते हाटक इत्यादि। मूले पश्यन्तु, हाटकः तापनीयः, सौवर्णो वा निष्कः इति। इत्यस्ति। तत्र हाटकः निष्कः, तापनीयः निष्कः, सौवर्णः निष्कः इति एवं रीत्या त्रीणि उदाहरणानि सम्भवन्ति। अत्र हाटकशब्दः, तापनीयशब्दः, सुवर्णशब्दः, येषां समानः एव अर्थः। एवं खलु? तद् व्याख्याता कथयति, हाटकस्य तपनीयस्य सुवर्णस्य वा निष्कपरिमाणको विकारः इत्यर्थः। निष्क इति कस्य कृते उच्यते? सुवर्णमुद्राविशेषः। सुवर्णमुद्राविशेषः निष्कशब्देन व्यवह्रियते। एवं खलु? तर्हि सुवर्णस्य पर्यायशब्दाः हाटक, तपनीय, सुवर्ण। सुवर्ण तु स्वयमेव अस्ति। तर्हि सर्वत्रापि अत्र कथं विग्रहः कर्तव्यः? हाटको निष्कः, हाटकस्य विकारः इति विग्रहः कर्तव्यः। तापनीयो निष्कः इत्यत्र तपनीयस्य विकारः इति विग्रहः कर्तव्यः। सौवर्णो निष्कः इत्यत्र सुवर्णस्य विकारः इति विग्रहः कर्तव्यः। सर्वत्रापि अणप्रत्ययः हाटकः, तापनीयः, सौवर्णः इत्यादीनि रूपाणि सिद्धानि भविष्यन्ति, वा न वा? तत्र व्याख्याता कथयति, पश्यन्तु, हाटकस्य, तपनीयस्य, सुवर्णस्य वा निष्कपरिमाणः विकारः इत्यर्थः। नाम इमानि उदाहरणानि अत्र साधनीयानि। हाटकः, तापनीयः, सौवर्णः। कः? निष्कः। निष्कः सर्वेषामपि विशेष्यभूतः एतेषां भवति, अतः उदाहरणत्रयम् अत्र सम्भवति। हाटकः निष्कः, तापनीयः निष्कः, सौवर्णः निष्कश्च इति। तापनीय इति कथयति तत्र किं? नित्यं वृद्धशरादिभ्येति मयटोपवादः। हाटकशब्दात् तत्र हाटकशब्दात् तु वृद्ध संज्ञत्वात् मैट् प्राप्तः, तं मैटं प्रबाध्य अण् भवति। परन्तु तपनीय इति शब्दः अस्ति खलु, पर्यायवाचकः, न तु तापनीयः इति खलु। तापनीयः यदि मूलशब्दः तर्हि तु मैट् प्राप्तः भवति, परन्तु तपनीयः इति मूलशब्दः यदि स्वीक्रियते तर्हि तु वृद्धत्वात् मैट् न प्राप्येत। शरादिगणे कदाचित् तपनीयशब्दः पठितः स्यात् तदा मैट् प्राप्तः स्यात्, परन्तु शरादिगणे तपनीय अस्ति वा इति द्रष्टव्यं सद्यः। यदि न तर्हि प्रकारान्तरेण अत्र प्रत्ययान्तरस्य प्राप्तिः दर्शनीया, तं प्रबाध्य प्रकृते अणः प्रवृत्तिः दर्शनीया। परन्तु व्याख्याता तु कथयति नित्यं वृद्धशरादिभ्ये मयटोपवादः। तथा चेत् प्रकृते तापनीय इत्येव शब्दः स्वीकृतः स्यात् इति भाति, न तु तपनीय। यदि तपनीय स्वीकुर्मः तर्हि तस्य वृद्धसंज्ञा एव न स्यात्, वा न वा? अपि च कथयति इतरत्र तु अनुदात्तादेश्च इति अयोपवादः। नाम हाटकशब्दः, सुवर्णशब्दः, तत्र अनुदात्तादेश्च इत्यनेन ऐं प्राप्तः भवति, तम् अयं प्रबाध्य अणः प्रवर्तते इति एतेन उच्यते। अग्रे कथयति गुञ्जाः पञ्चाद्यमाशकः।
ते षोडशाक्षः इत्यमरः। सुवर्णबिस्तौ हेम्नोऽक्षे इति च इति। नाम अमरकोशे सुवर्णशब्दस्य एवं रीत्या तत्र अन्येपि पर्यायशब्दाः अथवा शब्दाः उक्ताः वर्तन्ते। गुञ्जाः पञ्चाशद्यमाशकः, नैव पञ्चाद्यमाशकः, पञ्च आद्यमाशकः इति। ते षोडशाक्षः इत्यमरः। अमरे एवं रीत्या उक्तं वर्तते। अपि च सुवर्णबिस्तौ हेम्नो अक्षे इति च। तर्हि सुवर्णशब्दस्य बिस्त हेम् हेम्न हेम हम्नो अक्ष इति प्रायः लेखनदोषः स्यात्। हेम्न इति स्यात्, हेम्नो अक्षे च। नाम सुवर्णविषये तत्र सुवर्णशब्दस्य विवरणम् अमरकोशे अत्र अस्मिन् स्थले कृतं वर्तते इत्यर्थः। तत्र अन्येपि पर्यायवाचकाः शब्दाः सुवर्णशब्दस्य प्राप्ताः भवन्ति। तेभ्योऽपि तस्य विकारः इत्यस्मिन् अर्थे अणप्रत्ययः कर्तव्यः भवेत्। जातरूपः इत्यपि एकः अर्थः, एकन्नाम वर्तते खलु सुवर्णस्य। अतः एव तत्र बहुत्वं प्रयुक्तं जातरूपेभ्यः। तद्वाचिनः अन्येपि शब्दाः अत्र गृहीतुं शक्यते। कोशस्य अस्याः पङ्क्तेः स्पष्टतायै इतोपि कोशः उद्घाट्य द्रष्टव्यः भवतु। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। तत्र अग्रिमं सूत्रं भवति प्राणिरजतादिभ्यो इति। प्राणिरजतादिभ्यः इति एकं पदं भवति, पञ्चमी विभक्तेः बहुवचनान्तं तत्पदं भवति। ऐ ऐ इति प्रथमान्तं भवति। तत्र प्राणिरजतादिभ्यः इत्यस्य विग्रहः कर्तव्यः। तत्र प्राणिनश्च रजतादयश्च, प्राणिरजतादयः तेभ्यः प्राणिरजतादिभ्यः एवं खलु। रजतादिभ्यः इत्यस्य विग्रहः कर्तव्यः। कथं? रजतः आदिः येषां ते रजतादयः इत्येवं। बहुव्रीहि गर्भ इतरेतरयोगद्वन्द्वसमासः प्राणिरजतादिभ्यः इत्यस्मिन् पदे भवति। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् सूत्रात् अवयवे तस्य विकारः इति च अनुवर्तते। तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा ये तत्सर्वमपि अत्र अनुवर्तते। ततः सूत्रार्थः अस्माभिः द्रष्टव्यः। तत्र प्राणिवाचिनः सन्ति ये शब्दाः तेभ्यः, रजतादिगणे च पठिताः सन्ति ये शब्दाः तेभ्यः, षष्ठ्यन्तेभ्यः अवयवविकारार्थयोः न अवयवार्थे विकारार्थे च ऐ इति प्रत्ययो भवति इति अर्थः। एवं खलु। तत्र रजतादिगणे के के शब्दाः पठिताः सन्ति तान् एकवारं वयं पठामः। रजत, सीस, लोह, उदुम्बर, नीप, दारु, रोहितक, बिभीतक, पीतदारु, तीव्रदारु, त्रिकण्टक, कण्टकार एते शब्दाः रजतादिगणे पठिताः भवन्ति। सम्यक्। सूत्रार्थः ज्ञातः, रजतादिगणे पठिताः शब्दाः अपि ज्ञाताः।
प्राणिवाचकाः शब्दाः के के भवन्ति इत्यपि अस्माकं ज्ञानम् अस्त्येव। अतः उदाहरणे प्रविशामः। तत्र शौकं वाकं राजतं प्राणिवाचिभ्यः अयः उदाहरणद्वयं दत्तं। किं शौकं वाकं कथं विग्रहः कथयति? शुकस्य बकस्य वा अवयवः विकारो वा इत्यर्थः। शुकस्य अवयवः अथवा शुकस्य विकारः इत्यस्मिन् अर्थे अण। एवं किल? शौकं बकस्य अवयवः विकारो वा बाकम् एवं कथयति। प्राणिनां कुपूर्वम् इति इत्याद्युदात्तत्वात् अनुदात्तादेश्च इति अयोनप्राप्तिः। नाम फिट् सूत्रेण तत्र उदात्तत्वं विधीयते, अतः अनुदात्तादेश्च इत्यनेन अयः प्राप्तिर्न भवति इति कृत्वा तत्र एतेन सूत्रेण अय् उच्यते इत्यर्थः। सम्यक्। राजतं कथयति। अनुदात्तादित्वाद् अय् सिद्धे मयडबाधनार्थम् अय् विधिः। नाम प्रकृते अनुदात्तादेश्च इत्यनेन एव अय् भवितुम् अर्हति स्म। तथापि अत्र अय् विहितः कुतः? मयटः बाधनाय। अनुदात्तादेश्च इत्यनेन विधीयते यः अय् तस्य मयड् अपवादः, मयटोऽपि बाधः अत्र भवतु एतदर्थम् अयम् अय् आरब्धः इत्यर्थः। समीचीनम्। ततः अस्मिन् सूत्रे एतावानेव विशेषः। अग्रिमं सूत्रं पठ्यते। ङितश्च तत्प्रत्ययात् इति। ङितश्च सूत्रे प्रथमं पदं वर्तते ङितः, द्वितीयं वर्तते च, तृतीयं वर्तते तत्प्रत्ययात् इति। तत्र प्रथमं पदं ङितः, ङ इति यस्य सः ङित्, तस्मात् ङितः। सम्यक्। च इति अव्ययं भवति। तत्प्रत्ययात् ताभ्यां विहितः प्रत्ययः तत्प्रत्ययः, तस्मात् तत्प्रत्ययात् इति। सम्यक्। ङितः इति पञ्चम्यन्तं भवति वयं जानीमः। च इति अव्ययं भवति, तत्प्रत्ययात् इत्यपि पञ्चम्यन्तं भवति। एवं खलु? तत्र प्राणिरजतादिभ्यो ञ् इत्यस्मात् सूत्रात् अञ् इति अनुवर्तते। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे इत्यनुवर्तते। तस्य विकारः इति सूत्रं तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति च सूत्रम् अत्र अनुवर्तते। सम्यक्। तत्र व्याख्याता किमुच्यते तत् पश्यन्तु। तयोः विकारावयवयोः प्रत्ययः तत्प्रत्ययः। तत्प्रत्ययस्य इत्यस्य विग्रहं कथयन् अस्ति एषः। पूर्वम् अस्माभिरपि विग्रहः उक्तः, सोऽपि कश्चन भवितुम् अर्हति अवगमनाय, तथापि विग्रहः कर्तुं शक्यते। एतेनापि यः विग्रहः उच्यमानः वर्तते तदनुसारमपि सङ्गतिं कुर्मः। विशेषेण अवगमनम् उदाहरणे भविष्यति। किं कथयति? तयोर्विकारावयवयोः प्रत्ययः तत्प्रत्ययः। तदाह ङिद्यः इति मूले पश्यन्तु। ङिद्यः विकारावयवप्रत्ययः। नाम विकारार्थे अवयवार्थे च यः प्रत्ययः विहितः ङित्, तदन्तात् अञ् स्यात्। नाम तदन्तात् कः प्रत्ययः? अञ् इति प्रत्ययः भवति। तयोरेव अर्थयोः
कथयति विकारावयवयोः एव इत्यर्थः। नाम विकारावयवयोः एव अर्थयोः ऐ प्रत्ययः भवति इति। सम्यक्। नाम अत्र शब्दस्वरूपं कीदृशमपेक्षितं? तादृशमपेक्षितं यस्य अन्ते विकारार्थकः अथवा अवयवार्थकः प्रत्ययः भवति, परन्तु सः ङित् भवेत्। अस्तु। ततः च तादृशात् ङिदन्तात् पुनः ऐ प्रत्ययः भवति। तयोरेव अर्थयोः, अर्थे परिवर्तनं नास्ति। एवं खलु? उदाहरणे स्पष्टीभविष्यति। अग्रे कथयति मयटोपवादः मूले। नाम मयटः अपवादः अयं। कथयति शामिलस्य शामीलम्। तत्र व्याख्याता शम्याः विकारः अवयवो वा शामीलं शम्याश्लैम् इति पूर्वं पठितं खलु? तत्र शामीलम् इति रूपं साधितं खलु? अग्रे कथयति शामिलस्य विकारः अवयवः वा इत्यस्मिन् अर्थे ऐ शामिलम् इति भवति इत्यर्थः। शामिलम् इत्येव रूपं भवति। शामिलस्य विकारः अवयवः वा शामिलम् इत्येव रूपं भवति। अग्रे नित्यं वृद्ध इति मयटोपवादः। नाम नित्यं वृद्धरादिभ्यः इत्यनेन मयट् प्राप्तः भवति। तं मयटं प्रबाध्य इदं सूत्रं तत्र प्रवर्तते इत्यर्थः। अग्रे इदानीं भवतां मनसि एतावता प्रश्नाः जाताः सन्ति। नाम भोः आदौ तस्य ईदन्तं सम्पादनीयं, पुनः तस्मिन्नेव अर्थे तस्मात् प्रातिपदिकात् समानः एव प्रत्ययः वक्तव्यः इत्येतत् कथमेवं, कथमिदं, तेषां तस्याः जिज्ञासायाः समाधानम् अग्रे वक्ष्यति व्याख्याता। अस्तु, तर्हि दाधित्थम् अन्यदपि उदाहरणं पश्यामः। ततः सैद्धान्तिकीचर्चा अपि अत्र करिष्यते। किं कथयति? दाधित्थं कथयति दधित्थस्य विकारः अवयवः वा दाधित्थम् अनुदात्तादित्वात् ऐं। पूर्वमिदम् उदाहरणं पठितं खलु? अतः अनुदात्तादित्वात् ऐं ऐं भवति। दधित्थशब्दात् ऐं भवति। दाधित्थम् इति सिद्ध्यति। कथयति दाधित्थस्य विकारः दाधित्थं मयडपवादो ऐं। नाम दाधित्थस्यापि विकारः वक्तव्यः यदि, तर्हि दाधित्थम् इत्येव रूपं भवति। तत्र मयट् प्राप्तः भवति, मयटं प्रबाध्य ऐं भवति इत्यर्थः। प्रत्युदाहरणमादौ प्रस्तौति। ङितः किं बैल्वमयं। कथयति बिल्वादिभ्यो ण इति बिल्वशब्दात् अणि बैल्वः, बिल्वस्य विकारः अवयवो वा इत्यस्मिन् अर्थे। तस्यापि विकारः इत्यस्मिन् अर्थे मयडेव न त्वं। नाम मयडेव भवति, ऐं ऐं न भवति इति। कुतः? अणोञित्वा भावादिति भावः। नाम बिल्वशब्दाद् यः अणविहितः सः न ङित्, सः तु णित्। एवं खलु? इति भावः। नाम इति अत्र स्पष्टता कर्तव्या। अतः बिल्वशब्दात् अत्र बैल्व इत्यस्मात् मयडेव भवति, बैल्वस्यापि विकारः इति अर्थं वक्तुं न तु अण भवति इत्यर्थः। एवं खलु? एतावदुक्त्वा ततः अत्र कञ्चन विषयं कथयति। किम्? मूले तु यावान् विषयः उक्तः तावान् सम्पन्नः। इदानीम् अग्रे कथयति व्याख्याता किञ्चित् भाष्यस्य सिद्धान्तम् आदाय प्रतिपादयन् अस्ति अत्र। तत् किमिति चेत्
पश्यन्तु, कथयति भाष्ये तु विकारावयवप्रत्ययान्तत्वात् पुनस्तत्प्रत्ययाः अनभिधानात् न इत्याश्रित्य सूत्रमिदं प्रत्याख्यातं। सूत्रे अस्य सूत्रस्य प्रत्याख्यानं कृतं वर्तते। अनपेक्षा प्रकटिता वर्तते। इदं सूत्रं नापेक्षितमित्युक्तं वर्तते। विकारावयवप्रत्ययान्तात् पुनः तत्प्रत्ययाः, पुनः ते एव प्रत्ययाः तस्मिन्नेव अर्थे कर्तव्याः, तादृशम् अभिधानं नास्ति, तादृशाः प्रयोगाः न सन्ति। तस्य विकारः यः वर्तते तस्यापि विकारः इत्यस्मिन् अर्थेपि अभिधानं स्यात्, प्रयोगाः स्युः इति नास्ति इति कृत्वा अस्य सूत्रस्य अपेक्षैव नास्ति इति खण्डनं कृतं वर्तते। इदं सूत्रम् अनपेक्षितम् इति भाष्ये तत्र उक्तं वर्तते इत्यर्थः। समीचीनम्। ततः अस्मिन् सूत्रे तु एतावानेव विशेषः। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते क्रीतवत्परिमाणात् इति। तत्र क्रीतवत् इति एकं पदं भवति, अव्ययपदं तद्भवति। परिमाणात् इति पदान्तरं भवति। पञ्चम्यन्तं परिमाण इति शब्दस्य पञ्चमी विभक्तेः एकवचने परिमाणात् इति भवति। एवं खलु प्रकृतसूत्रं प्रति अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः इत्यस्मात् इति समग्रमपि सूत्रं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति च सूत्रम् अत्र अनुवर्तते। समीचीनम्। क्रीतः इव क्रीतवत् वति प्रत्ययः अत्र वर्तते, तेन तुल्यं क्रिया चेद्वतिः, अग्रे तत् पठिष्यते। अतः वति प्रत्ययान्तत्वात् अस्य अव्ययत्वं बोध्यं क्रीतवत् इत्यस्य पदस्य। तत्र सूत्रार्थः द्रष्टव्यः। मूले पश्यन्तु किं कथयति। प्राग्वहतेष्ठक् इति, यथा प्राग्दीव्यतोण् इति प्रथमः महत्सर्गः दृष्टः खलु। दीव्यति खनति, तेन दीव्यति खनति चेति चितमित्यतः पूर्वम् अण् भवति, अण् अधिक्रियते, स च औत्सर्गिकः अण्। तादृशः एव एकः अधिकारः अग्रे पठिष्यते अस्माभिः, प्राग्वहतेष्ठक् इति। तद्वहति रथयुगप्रासङ्गम् इत्यत्र वहति इति यदा गच्छति ततः पूर्वं ठकः अधिकारः बोध्यः इति वक्ष्यते। तद्वहति रथयुगप्रासङ्गम् इति तत्र उच्यते। ततः प्राक् ठग् अधिक्रियते इति वक्ष्यते। अग्रे चतुर्थाध्यायस्य चतुर्थपादस्य प्रथममेव इदं सूत्रं भवति। किं प्राग्वहतेष्ठक् इति अग्रे कथयति। इत्यारभ्य नाम इति सूत्रादारभ्य क्रीतार्थे ये प्रत्ययाः येनोपाधिना परिमाणाद् विहितास्ते तथैव विकारे अतिदिश्यन्ते। एतत् सूत्रं पुनः, सूत्रस्य अर्थः अस्माभिः पुनः द्रक्ष्यते। सूत्रस्य केवलः पदच्छेदः अद्य दृष्टः इत्येव चिन्तयन्तु। अर्थः उदाहरणम् इतोपि विस्तरेण अत्र चर्चा कर्तव्या वर्तते। तदिदं सर्वं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे तावान् अयमेव विशेषः अत्र अस्ति। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तः कौमुदीयं विरच्यते।
सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च प्राग्दीव्यतीयप्रकरणस्यास्य तृतीयः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः।